As the sun rises, it dispels darkness, awakens life, and nourishes all beings. In our next performance, we turn our hearts to Lord Surya, the radiant deity of sun, through the sacred verses of Suryashtakam, an 8th stanza hymn found in the Samba Purana. This powerful composition is more than a prayer. It is an offering of gratitude for health, abundance, courage, and spiritual awakening. Through each expressive movement, witness the embodiment of Surya's divine qualities, his power to heal, his strength to empower, and his light that guides us along the path of truth and righteousness. Choreographed in the Kuchipudi style, blending the rhythmic purity of Nritta with the expressive storytelling of Nritya, this performance comes to life under the artistic direction of Mrs. Pratyusha Apparasu, founder-director of Laya Dance Academy. Please welcome the radiant performers, Sonu Venkatraman, Archana Sugumaran Bokka, Maulika Bolinadi, Sneha Koparapu, Samandita Susala, Vidula Sudesh, Akshaya Gokula Krishna, and Harshini Palakul, as they invoke the brilliance of the sun through this devotional tribute. धिम त तज्जम तद्ध त गडतक तर्गडदम तज्जम तत धिम त तज्जम तकध त गडतक तर्गडदम तज्जम त धिम त तद्ध त गडतक तर्गडदम तज्जम तक धिम त तद्ध त गडतक तर्गडदम तज्जम त धिम त तद्धिम त तज्जम तज्जम तकजम तज्जम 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 तकजम तज्जम किटजम तज्जम तद्धिगडत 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 तम तज्जम तज्जम तकजम तज्जम किटजम तज्जम तद्धितर्गडदम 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 तम तज्जडु तज्जडु तकजडु तज्जन किटजडु तज्जन गडतक तर्गडदम गडतक तर्गडदम गडतक तर्गडदम आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते अरुणाय नमः ॐ अरुणाय नमः तद्धितकधिनजं तज्जं तद्धितकधिनजं तक्कजं तद्धितकधिनजं तक्किटजं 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 सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् ॐ आदित्याय नमः ॐ आदित्याय नमः तत्त्वं तत्त्वं गडतकतकद्धि तत्त्वं तत्त्वं गडतकतद्धि तत्त्वं तत्त्वं गडतकतद्धिक्किटकुत्तज्जं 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 लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं
सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ अच्युताय नमः ॐ अच्युताय नमः తడిత ధనత ధనత జండుత జండుత ధిమిత ధిమిత కిటత తడిత ధనత ధనత జండుత ఛం తచ్చం తచ్చం त्रैगुण्यं च महाशूरं ब्रह्म विष्णुः महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महाशूरं ब्रह्म विष्णुः महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ भानवे नमः ॐ भानवे नमः తతజం కుతజం తజం తతజం కుతజం కుతకజం తతజం కుతజం తకటజం త తకటజం త తకటజం बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम् ॐ सुवर्चसे नमः ॐ सुवर्चसे नमः తక్కిడతగజం ఉదక్కిడతగజం ఉదక్కి తక్కిడతగజం తజ్జం తద్దిక్కి టక్కుజం తజ్జం తద్దిక్కి టక్కుజం తజ్జం తద్దిక్కి టక్కుజం बन्धूकपुष्पसङ्गासं हारकुण्डलभूषितम् एकचक्रहरं देवं तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्गासं हारकुण्डलभूषितम् एकचक्रहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ उज्ज्वलाय नमः ॐ उज्ज्वलाय नमः తరిత తకత జడుత తకత ధిమిత తకత కిటత తరిత జడుత ధిమిత కిటత తత కిటతం తకత కిటతం तं सूर्यं लोककर्तारं महातेज प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं लोककर्तारं महातेज प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ कान्तिदाय नमः ॐ कान्तिदाय नमः తక్కధిడ తద్ధిత్త తక్కధిడ తద్ధిత్త తక్కధిడ తద్ధిత్త తతం ఉదత్తిత్త తతం ఉదత్తిత్త తతం श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ भगवते नमः ॐ भगवते नमः తగదరజం తజ్జం తజ్జం తగచ్చం చిత్తగదరజం తజ్జం తజ్జం తగచ్చం తగచ్చం తగదరజం తజ్జం తజ్జం తగచ్చం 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 ॐ अरुणाय नमः ॐ आदित्याय नमः ॐ अच्युताय नमः ॐ भानवे नमः ॐ सुवर्चसे नमः ॐ